ओम विष्णुर्विष्णुः गंगे च वने चैव गोदावरी सरस्वती नर्मदे सिन्धु कुरुव्रतकाय गंगा प्रवसम् एतानि पुण्यतीर्थानि मे फलार्पण काले भवन्तु। यं विष्णुर्विष्णुः ओम श्रीलक्ष्मीनृसिंहाय नमो नमः। अथ यजुर्वेदः चत्वारिंशत् अध्यायः ईशावास्योपनिषत्। हरि ओम्। ईशावास्यमिदं सर्वं यत् किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृध्रः कस्य कुर्वन्नेवेय कर्माणि जीवेत् सतं समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरः आशुर्यानां ते लोका अन्नेन तमसावृता तंस्ते प्रेत्याय गच्छति ये केचात्मनो जनाः अनिजदेकं मनसो जवीयोनैन देवाप्नुवन् पूर्वमर्ष तदभावतोऽन्यान्नातीति तिष्ठ तस्मिन्नपो मातरीश्वा दधाति तदैजति तनैजति तदनन्तर स सर्वस्य तदु सर्वस्य वायतः यस्तु सर्वाणि भूतान्यात्मनेवानुपश्यति सर्वभूतेषु चात्मानं ततो न चिकित्सति यस्मिन् सर्वाणि भूतान्यात्मेवाभूद्विजानत तत्र को कः शोकैकत्वमनुपश्यतः सपर्यगासु क्रमात्राणमस्नावीरं शुद्धं पापभेदं कविर्मनीषी परिभूः स्वयंभूर्यथा तथ्यतोऽर्थ दददा शाश्वतीभ्यः समाभ्यः अन्धं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो सम्भूत्याङ्रतः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रूमधीराणं येन तद्विचचकिरे सम्भूतिं च विनाशं च यस्तद्वेदो वयं सह विनाशेन मृत्युं तीत्वा सम्भूत्यामृतमश्नुते अन्धं तमः प्रविशन्ति ये विद्यामुपासते तत भूय इव ते तमो ऊय विद्यायां अन्यदेवाहुर्विद्यया इति शुश्रुमधीराणं येन तद्विचचकिरे विद्या च विद्यं च यस्तद्वेदो वयं स अविद्ययामृतं तीत्वा विद्ययामृतमश्नुते वायुरानिलममृतमथेदं भस्मान्तं शरीरम् ॐ क्रतु स्मर क्लीवे स्मर कृतं स्मर अग्नेनये सुपथाराये अस्मान् विश्वानि देव बपुनानि विद्वन् युयुध्यस्म जुहुराणमेन भूयिष्ठं ते नमः उक्तिं विधेम हिरण्मयेन पात्रेण सत्याशापहितं मुखं जोषावादित्यपुरुषः सोषावहम् ओम खं ब्रह्म हरि ओम। उग्रं वीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नृसिंहं वीर्याणं मृत्युर्मूर्तिं नमाम्यहं सप्तमुख्यो नृसिंहेन सह सप्तमुख्य महालक्ष्मीनमोस्तुते। ओम श्री लक्ष्मीनृसिंहाभ्यां फलानि इमानि समर्पितानि सन्तु सर्वेषां मङ्गलं भवतु। विश्वे कोऽपि क्षुधार्थः तृषार्थः न भवेत् कुत्रापि जलक्लिष्टं न भवेत् कुत्रापि जलप्लावनाधिकेन जनधनानां क्षयं न भवतु इति धिया अहम् अस्मिन् पुण्य पूनानगर्यां सोमनाथालये प्रभु सोमनाथ ओम नमो नमः बुद्धीश्वराय नमो नमः ओम नमो नमः सोमेश्वराय नमो नमः ओम नमो नमः नागेश्वराय नमो नमः ओम नमो नमः केदारेश्वराय नमो नमः ओम नमो नमः विश्वेश्वराय नमो नमः ओम नमो नमः ओंकारेश्वराय नमो नमः ओम नमो नमः महाकालेश्वराय नमो नमः ओम नमो नमः त्र्यंबकेश्वराय नमो नमः ओम नमो नमः भीमशंकराय नमो नमः ओम नमो नमः कृष्णेश्वराय नमो नमः ओम नमो नमः वैद्यनाथेश्वराय नमो नमः
ओम नमो नर्मदा मल्लिकार्जुनेश्वराय नमो नमः। ओम नमो नर्मदा रामेश्वराय नमो नमः। ओम नमो नर्मदा लोकनाथाय नमो नमः। ओम नमो नर्मदा लिंगराजाय नमो नमः। ओम नमो नर्मदा चंडेश्वराय नमो नमः। ओम नमो नर्मदा गोकर्णेश्वराय नमो नमः। ओम नमो नर्मदा ईशानेश्वराय नमो नमः। ओम नमो नर्मदा गौतमेश्वराय नमो नमः। ओम नर्मदा गोदावरीशाय नमो नमः। ओम नमो नर्मदा गंगाधराय नमो नमः। ओम नमो नर्मदा जमुनाधिपतीश्वराय नमो नमः। ओम नमो नर्मदा सरस्वतीश्वराय नमो नमः। ओम नमो नर्मदा सिन्धुपतीश्वराय नमो नमः। ओम नमो नर्मदा कावेरीश्वराय नमो नमः। ओम नर्मदा तापेश्वराय नमो नमः। ओम नमो नर्मदा महादेवाय नमो नमः। सर्वेषां मङ्गलं भवतु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् श्रीलक्ष्मीनृसिंहार्पणमस्तु। यत् मया कृतं तत्सर्वं लक्ष्मीनारायणाभ्यं फलानि इमानि विश्वकल्याणाय हित्यर्थे समर्पितमस्तु। ओम श्री लक्ष्मीनृसिंहाभ्यां नमो नमः। ओम श्री लक्ष्मीनृसिंहाभ्यां महालक्ष्मी लोकनारायणाभ्यां नमो नमः। ओम महालक्ष्मी नमो नमः। नमो नारायण नमस्ते गरुडारूढे गोळासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते। अन्नपुण्ये सदा पुण्ये शंकर प्राणवल्लभे ज्ञान वैराग्यं सिद्धार्थं च भिक्षन्ति च म पार्वती। ओम श्री लक्ष्मीनृसिंहाभ्यां नमो नमः। एतानि एतत् फलार्पणेन एतेन फलार्पणेन यथा मम मनस्कामना सिद्धिर्भवेत्। येषां दातॄणां सहायतया भवतः पूजनम् अहं करोमि। तेषां सर्वेषां मनस्कामना सिद्धिर्भवतु। मम बुद्धीश्वर मन्दिरस्य यथा नवनिर्माणं भवेत् तथैव अविवरं गच्छतु। येन भवतः हे बुद्धीश्वर भवतः नवनिर्मितं दिव्यमन्दिरेण यथा भवान् विराजमान् करिष्यति तद् करिष्यति तथैव वरं देहि। ओम श्री लक्ष्मीनृसिंहाभ्यां नमः। अत्र ममेव कोऽपि कश्चिदपि स्वार्थः नास्ति। यद्वा अस्ति तत्सर्वं क्षणिकम् अस्ति, तस्य कोऽपि लाभः न वर्तते। अतएव हे प्रभु नारायण श्रीहरिनारायण जनकल्याणं कुरु प्रभु, विश्वमङ्गलं कुरु, सर्वेषां मङ्गलेन एव स्वस्य मङ्गलं भवेत् इति ध्येया सर्वे भारतीयाः, सर्वे उत्कलीयाः, सर्वे महाराष्ट्रीयाः, सर्वे विश्ववासिनः यथा एकी आत्मभूय एक मतिर्भूय यथा कर्म करिष्यन्ति तथैव वरं देहि। सर्वेषां मङ्गलं भवतु। ओम श्री लक्ष्मीनृसिंहार्पणमस्तु।